श्रीमते रामानुजाय नमः श्रीमते निगमान्तमहादेशिकाय नमः श्रीकोदास्तुतिः श्रीमते निगमान्तमहादेशिकाय नमः श्रीमान् वेङ्कडनाधार्य कविदार्किकेशरी वेदान्ताचार्यवर्यो मे सन्निधत्तां कृती श्रीविष्णुचित्तकुलनन्दनकल्पवल्ली श्रीरङ्गराजहरिचन्तनयोगदृश्यां साक्षा क्षमां करुणया कमलामि वाण्यां कोधामनन्यचरणश्चरणं प्रबे श्रीविष्णुचित्तकुलनन्दनकल्पवल्ली श्रीरङ्गराजहरिचन्तनयोगदृश्या साक्षात् क्षमां करुणया कमलमि वाण्यां कोडामनन्यचरणश्चरणं प्रब्ये वैदेशिकस्रुतिक्रामपि भूयसीनां वर्णेषु मातिमहिमा नहि मातृचान्ते इत्थं वितन्तमपि मां सहसैव कोरे मौनत्रको मुकरयन्ति गुणास्त्वदीयाः त्वत्प्रियशस्त्रवनयोरमृताय मानां तुल्यां द्वदीयमनिनोपुरसिञ्चितानां कोरे त्वमेव जननि त्वदभीष्टबार्हां वाचं प्रसन्नमधुरा मम कृष्णान्वयेन ददतीं यमुनानुभावं दीर्थैर्यधा वधवहाह्य सरस्वदिं ते को दे विहश्वरधियां भवती कडाक्षात् वाचस्फुरन्तीमहरन्तमुचः कवीनाम् अस्मातृषा मम कृतौ सिरदीक्षितानाम् अन्ना देवि दयते यदसौ मुकुन्दः तन्निश्चितं नियमितस्तव मौलिताम्ना तन्त्री निनादमधुरैश्च किरां निकुम्बैः सोनातरेभि कुचयोरभितुङ्गभद्रा वाचां प्रवाहनिवहेभि सरस्वदिन्त्वम् अप्राकृतैरपि रसै विरजास्वभावात् कोदाभिदेवि कमिदुर्ननु नर्मदासि वल्मीकतश्रवणतो वसुतात्मनस्ते जातो बभुवसमुनिः कविसार्वभौमः को दे किमत्पुदमितं स्वदन्ते वक्त्रारविन्दमहरन्दनिभाप्रबन्ताः भोक्तुं तव प्रियतमं भवदीव को दे भक्तिं निजां प्रणय कृणन्तः उच्चावचैर्विरहशङ्कमधैरुतन्दैः हृदयं मातः समुत्तिधवती मदिविष्णुचित्तं विश्वो भजी वियममृतं वचसादुकानां तापच्चितं हिमरुचिरिव मूर्तिमन्यां चन्तः भयोति दुखि दुहिदुः सहजामिदु तादस्तु ते दिलेशवश्यात् कर्णामृतैः सुदीसतैरनवाब्धपूर्वं द्वन्मौलिगन्धसुभकामुपकृत्य मालां लेपे महत्तरपदानुगुणं प्रसादं दिग्दक्षिणापि परिपत्रिमपुण्यलव्यात् सर्वोत्तरा भवति देवि दवावदारात् यत्रैवरङ्गपदिना बहुमानपूर्वं निद्रालुनापि नियतं निकिता कटाक्षाः प्रायेण देवि भवति व्यवदेशयोगात् कोधावरी जगदितं वयसा पुनीते यस्यां समेत्य समयेषु शिरं निवासात् भाकीरथीप्रभृतयोऽपि भवन्ति पुण्याः न के च सु तन्नुपक्षिरथः कथं ते जातः स्वयं वरपति पुरुषः पुराणः एवं द्विधा समुचितं प्रणयं भवत्याः सन्तर्चयन्ति परिहा सखिरः सखीनाम् त्वद्भुक्तमाल्यसुरभीकृतचारुमौलेः हित्वा भुजान्त्रकथामपि वैजयन्तीं पत्युस्तवीश्वरिमितः प्रतिकादलोलाः प्रह्लादपत्ररुचिमारचयन्ति भृङ्गाः आमोतवत्यपि सदा हृदयङ्गमापि न्वितापि ललितापि कुणोतरापि मौली स्वच्छा तव कोधे भवत्यतरिता खलु वै जयन्ती द्वन्मौलिता मणिविभो शिरसा गृहीते स्वच्छन्तकल्पितसपीति मञ्चुस्वनामधुलिको विदतुस्वयं ते वरं कमपि मङ्गलदूयकोशं विश्वायमानरजशा कमलेन नाम्बौ वक्षस्ते च कमलास्तनचन्दनेन आमोदितोऽपि निगमै मे तत्ते नदेन शिरसा तव मौलिमाला चूठा पदेन परिगृह्य तवोतरीयम् मालामभितळकैरदिवाश्य तत्तां प्रायेण रङ्गपदिरेश विभक्तिको रे सौभाग्यसम्पदभिषेकमहाधिकारम् तुङ्गैरकृत्रिमहिरस्वयमुक्तमाङ्गैः यं सर्वगन्धैरि सादरमुत्त्वहन्ति आमोदमन्यमरि मालिकाभिः सोभि त्वकीयकुटिलालकपासितापिः धन्ये पितुरुत्तमाङ्गे त्वन्नौलिमाल्यपरसंबरेण भूयः इन्दीवरश्च जिवात्ततति द्वतीयानि आके कराणि बहुमानविलोकितानि रङ्गेश्वरस्य तव च प्रयानुबन्धात् अन्योन्यमाल्यपरिवृत्तिमपिष्ट ुवन्दः वाचा वसुते रसिकास्त्रिलोकीं न्यूनाधिकत्वसमर्त्वा विषयविवादैः दूर्वाढलप्रतिमया दवदेहकान्त्या कोरोचना रुचिरया च रुचेन्त्रिरायाः आसीतनूजितशिखावलखण्ठोभम् माङ्गल्यतं प्रणमतामधुवैरिकात्रम् अच्छं समच्य नियमैर्निगप्रसूनैः नादं द्वया कमलया च समीयिवांसं मादश्चिरं निरविचन्निजमाधिराज्यं मान्यामनुप्रभृतयो तस्ते। आत्रा परादिनि जनेभ्यभिरक्षणार्थं रङ्केश्वरस्य रमया विनिवेद्यमाणि पार्श्वे परत्र भवति यदि तत्र नासीत् प्रायेण देवि वदनं परिवर्तितं स्यात् कोदे गुणैरबणयन् प्रणथापरादान् वृक्षेप एव दवभोगरसानुकूलः कर्मानुपन्तिफलधानरदस्य भर्तुः स्वातन्त्र्यदुर्व्यसनमर्भितानितानं रङ्के तदिग्गुणवतो रमैव को दे कृष्णाम्बुधस्य कडितां कृपया सुवृष्टया दौर्कद्यदुर्विषविनाशसुधानीं त्वां सन्तः प्रपत्य चमयन्तशिरेण तापान् जाता परा तमपि मामनुकम्प्य को रे गोत्री यदि त्वमसि युक्तमिदं भवत्याः वात्सल्यनिर्परदया जननीं कुमारम् స్తన్య వర్తయది దీ శతమినీనా చారుుకల్హారహస్థనరణమితీ శాంతవాత్సల్య సింధు గో అలకవిని షక్కునాథా విలసతు హృతి గోదా విష్ణుచిత్మ शतकमणिनीला चारुकल्हारहस्ता स्तनपरनमिताङ्की शान्तवात्सल्यसिन्दुः अलकविनिहितापि शक्ति आकृष्टनातां विलसतु हृदिकोधा विष्णुसित्तात्मचानः इरि विकसितभक्तेरुत्थितां वेङ्कटेशात् भगुगुणरमणीयां भक्तिको दा स्तुतिन्यः सा भवति बहुमान्य श्रीमतोरङ्गभद्तुः चरणकमलसेवां शाश्वतीमभ्युपैषन् इडि विकसितभक्तेरुत्थितां वेङ्कटेशात् बगुगुणरमणीयां भक्तिको दा स्तुतिन्यः ස භවති භගෝමානය ශ්‍රීම තෝරංග බතුගෝ. චරණකමලසේවා ශාශ්පදීම් අ්‍යු භයේෂන. ශ්‍රීකෝදස්තුතියි උත්සුම් ශ්‍රී ආණනාා නාශෂි අත්‍රපටි කළේ චරණ. කවිධාර්කිික සිංහාය කල්යාාන ගුණසාලිනේ. ්‍රීමතයේ පෙන්කඩේ ශාය බේදාන් තගොරවේන මැහැ. அனைவருக்கும் ஆண்டாளியின் அனுகிரகம் கிடைக்கட்டும் நன்றி